ॐ श्रीपरमात्मनि नमः अथ द्वितीयोऽध्यायः सञ्जय उवाच तं तथा कृपयावेष्टमश्रुपूर्णाकुलेक्षणम् विशीदन्तमिदम् वाक्य मुवाच मधुसूदनः श्रीभगवानुवाच कुतस्त्वा कस्मलमिदम् विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्य मा कीर्ति करमार्जुना क्लैब्यम् मास्म गमः पार्थ नैतत्त्वय्युपपद्यते क्षुद्रम् हृदय दौर्बल्यम् त्यक्तो परन्तप अर्जुन उवाच कथं भीष्ममहम् साङ्ख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हा गुरुनहत्वा हि महानुभावान् श्रेयो भोक्तुम् भक्ष्यमपीह लोके त्वार्थकामास्तु गुरु निहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् न नाचै कतरन्नो गरीयो यत्त्वा जयेम यदि वा नो जयेयुः यानेव हत्वा न जिजीविषामस्तेव स्थितः प्रमुखे धार्थराष्ट्रः कार्पाण्यदोषो पहतः स्वभावः पृच्छामि त्वाम् धर्मसम्मूढ चेतः यच्छ्रेयः निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहम् शाधि माम् त्वाम् प्रपन्नं न हि प्रपश्यामि ममापनुद्यात् यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमा वसपत्नमृद्धम् राज्यम् सुराणामपि चाधिपत्यम् सञ्चय उवाच इवमुक्त्वा ऋषिकेशं गुडाकीशः परन्तप न योत्स्य इति गोविन्द मुक्त्वा तूष्णिम् बभूवः तमुवाच ऋषिकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदम् वचः श्रीभगवानुवाच अशोच्यानन्वशोचस्त्वं प्रज्ञावातांश्च भाषसि गतासु न गतांशुंश्च नानषोचन्ति पण्डिताः न ना त्वेवाहम् जातुनासम् न ना त्वम् जनाधिपः न चैव न भविष्यामः सर्वे वयमतः परम् देहि नोऽस्मिन् यथा देहि कौमारम् यौवनं जरा तथा देहान्तरप्राप्ति धीरस्तत्र न मुयति मात्रास्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदः आगमापायिनो नित्यास्तास्ति स्वभारत यम् हि न व्यथयन्त्येते पुरुषम् पुरुषर्षभ समदुःखसुखम् धीरं सोमृतत्वाय कल्पते नासतो विद्यति भावो नाभावो विद्यति सतः उभयोरपि दृष्टान्तस्त्वनयोस्तत्त्वदर्शिभिः अविनाशि तु तद्विद्धि येन सर्वमिदम् ततम् विनाशमव्ययस्यास्य न कश्चित्कर्तुमर्हति अन्तवन्त इमे देहा नित्यस्योक्तः शरीरिणः अनाशीन प्रमेयस्य तस्माद्युध्यस्वभारत य एनम् वृत्ति हन्तारम् यश्चैनम् मन्यते हतम् उभौ तौ न ना विजानीतो नायम् हन्ति न हन्यते न जायति म्रियति वा कदाचिन् नायम् भूत्वा भवितावान न भूयः अजो नित्यः शाश्वतोऽयम् पुराणो न हन्यते हन्यमानि शरीरे वेदाविनाशिनम् नित्यम् येन माजमव्ययम् कथम् स पुरुषः पार्थ कम् खातयति हन्तिकम् वासांसि जेणानि यथा विहाय नवानि गृहणाति नरोपराणि तथा शरीराणि विहा न्यन्यानि सैयाति नवानि देहि नैनम् छन्दन्ति शस्त्राणि नैनम् दहति पावकः न चैनम् क्लेदयन्त्यापो न शोषयति मारुतः अच्छेद्योयमदायो मा क्लेद्यो शोषैव च नित्यः सर्वगतः स्थाणु सनातनः अव्यक्तोऽयमचिन्त्यय मा विकार्योऽयमुच्यते तस्मादेवम् विदित्वैनम् नानुशोचितुमर्हसि अथ चैनं नित्यजातम् नित्यम् वा मन्यसीमृतम् तथापि त्वं महाबाहो नैवं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युर्ध्रुवं जन्म मृतस्य च तस्मादपरिहार्ये थे न त्वं न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तानिधनान्येव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेन माश्चर्यवद् वदति तथि वचान्यः आश्चर्यवच्चैनमन्यः शृणोति श्रुत्वा पीनम् वेदना चैव कश्चित् देहि देहि सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि धर्म्याद्धि युद्धाश्रेयोऽन्यत् क्षत्रियस्य न विद्यते यदृच्छया चोपपन्नम् स्वर्गद्वारमपावृतम् सुखिनः क्षत्रियः पार्थ लभन्ते युद्धमीदृशम् अथ चित्त्वमिमम् संग्रामं सङ्ग्रामम् न करिष्यसि ततः पापमवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययाम् संबावितस्य चाकीर्तिर्मरणादतिरिच्यते भयाद्रणादुपरतम् मन्स्यन्ति त्वाम् महारथः येषाम् च त्वम् बहुमतो भूत्वा यस्य शिलाघवम् अवाच्य वादांश्च बहून् वदिष्यन्ति तवाहितः निन्दन्तस्तव सामर्थ्यम् ततो दुःख खतरम् नु किम् हतो वा प्राप्स्यसि स्वर्गम् जित्वा वा भुक्षसे महीम् तस्मदुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समीकृत्वा लाभालाभौ जया जयौ ततो युद्धाय युज्यस्व नैवम् पापमवाप्स्यसि एषा तिभिता साङ्ख्ये बुद्धिर्योगे त्वमाम् शृणु युक्तो यया पार्थ कर्मबन्धं प्रहस्यसि नेहा भिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यव व्यवसायात्मिका बुद्धिः रेकेह कुरुनन्दना बहुशाखायनन्ताश्च बुद्धयव्यवसायिना यामिमम् पुष्पिताम् वाचम् प्रवदन्त्य वेदवादरतः पार्थ नान्यदस्तीति वादिनः कामात्मानः स्वर्गपरा जन्म कर्म फलप्रदाम् क्रियाविशेषबहुलाम् भोगैश्वर्य गतिम् भो प्रति तया व्यवसायात्मिका बुद्धिः समाधौ न विधीयते त्रैगुण्य विषया विदा निस्त्रैगुण्य भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान् यावानर्थ उदपानि सर्वतः सम्प्लुतोदकी तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलीषु कदाचन मा कर्मफलहितोर्भू माति सङ्गोऽस्त्व कर्मणि योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्यः समो भूत्वा समत् त्वं योग उच्यते दूरेण य वरम् कर्म बुद्धियोगाद्धनञ्जय बुद्धौ शरणमन्विच्छ कृपणः फलहे बुद्धियुक्तो जहातीह उभे सुकृतदुष्कृते तस्माद् योगाय युज्यस्व योगः कर्मसु कौशलम् कर्मजम् बुद्धियुक्ता हि फलम् त्यक्त्वा मनीषिणः जन्म पदम् गच्छन्त्यनामयम् यदा ते मोहकलिलम् बुद्धिर्व्यतितरिष्यति तदा गन्तासि निर्वेदम् श्रोतव्यस्य श्रुतस्य च श्रुतिवि यदास्थास्यति यदा स्थास्यति निश्चला समाधावचला बुद्धि तदा योगमवाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्थस्य केशव स्थिताधिः स्थिताधीः किम् प्रभाषेत किमासीत व्रजेत किम् श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थ मनोगतान् आत्मन् ये वात्मना तुष्टः स्थितप्रज्ञस्तदुच्यते दुःखेष्वनुद्विग्नमनः सुखेषु विगतप्रिय वीतरागभयक्रोध स्थिताधीर्मुनिरुच्यते यः सर्वत्र नभिस्नेहस् प्राप्य शुभाशुभम् नाभिनन्दति न ना द्वेष्टी तस्य प्रज्ञा प्रतिष्ठिता यदा सहरति चायम् कूर्मोऽङ्गानीव सर्वशः इन्द्रियाणेन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जम् रसोऽप्यस्य परम् दृष्ट्वा निवर्तते यततोऽपि कौन्तेय पुरुषस्याविपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य आसीतमत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः सङ्गस्तेषोपजायते सङ्गात् सञ्जायते कामः कामात् क्रोधोऽभिजायति क्रोधाद्भवति सम्मोह सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति राग विषया निन्द्रियश्चरन् आत्मवश्यैर्विधेयात्मा प्रसादमधिगच्छति प्रसादि सार्वदुःखानाम् हानिरस्योपजायते प्रसन्ना चेतसो याशु बुद्धिः पर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न च भावयतः शान्ति रशान्तस्य कुतः सुखम् इन्द्रियाणाम् हि चर्ताम् यन्मनो नु विधीयते तदस्य हरति ्याम् वायुर्नावमि वाम्पसी तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणिन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता यानि सर्वभूतानाम् तस्यां जागर्ति संयमी यस्याम् जागर्ति सा निशा पश्यतो मुनेः आपूर्यमाणमचलप्रतिष्ठम् समुद्रमापः प्रविशन्ति यत् तत्काम यम् प्रविश्यन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय कामान् यः सर्वान् पुमांश्चरति निःस्प्रियः निर्ममो निरहङ्कारः सशान्तिमधिगच्छति एषा ब्रामी स्थितिः पार्थ नैना प्राप्य विमुह्यति स्थित्वास्यामन्तकालेऽपि ब्रह्म निर्वाणमिच्छति स्थित्वास्यामन्तकालेऽपि ब्रह्म निर्वाण मृक्षति ब्रह्म विद्यायाम गीता सूप निष्त्सो विद्याष्ण्जुन संवादे सांख्य योगो नाम द्वितीयध्याय अविनाशी सहज सुखराशी हे नाथ हे मेरे नाथ मैं आपको भूलू नहीं ही नाथ ही मेरे नाथ मैं आपको भूलूँ नहीं नारायण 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 नारायण